ईपीजी पाठशालायाम् अद्य समेषाम् अत्र स्वागतं सुस्वागतं। मम नाम डॉक्टर विष्णुपद महापात्रो अस्ति। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्यायवैशेषिक विभागे सहायकाचार्य पदेन कार्यरतो अस्मि। मदीय निर्धारित पाठ्यक्रम विषयो अस्ति न्याय सिद्धांत मुक्तावल्याः अनुमानखण्डः। तत्र इदम् अवधातव्यं, न्याय सिद्धांत मुक्तावल्यां खण्डचतुष्टयं विद्यते। आदौ प्रत्यक्षखण्डः, तदनन्तरम् अनुमानखण्डः, उपमानखण्डः, शब्दखण्डश्चेति। अयं च न्याय सिद्धांत मुक्तावली ग्रन्थः न्याय वैशेषिक दर्शनयोः एकः मौलिक ग्रन्थः विद्यते। अस्य ग्रन्थस्य मूलभूत नाम आसीत् भाषा परिच्छेदः। अस्य भाषा परिच्छेद ग्रन्थस्य कर्ता विश्वनाथ पंचानन भट्टाचार्य एव। विश्वनाथ पंचानन भट्टाचार्यस्तु आदौ 68 इति कारिकां निर्माय कारिकावली रूपेण अस्य ग्रन्थस्य रचनां कृतवान् अयं विश्वनाथः। कारिकावली ग्रन्थस्य निर्विघ्न परिसमाप्तये च मंगलानि मंगलमध्यानि इत्यादि न्यायम् अनुसृत्य आदौ भगवतः कृष्णचन्द्रस्य स्मरणं कृतम्। तत्र अयमेव मंगलश्लोक विद्यते। नूतन जलधर रुचये गोपवधूटिदुकुल चौराय तस्मै कृष्णाय नमः संसार महिरुहस्य बीजाय। अनेन मंगलाचरणेन यथा कृष्णस्य स्तुतिः विश्वनाथेन कृता, तथैव जगतः निमित्त कारणम् ईश्वरः इत्यपीतैः जगत् कारणत्वम् अत्र साधितम्। परन्तु अस्याः कारिकायाः अवगमने काठिन्यम् अस्ति इति कृत्वा शिष्याणाम् अवगमने बोधने च सहजरूपता भवेत्। तदर्थम् अस्याः कारिकावल्याः व्याख्यानमपि तैः कृतं। तच्च व्याख्यानं न्याय सिद्धांत मुक्तावली रूपेण प्रतिष्ठितम्। मुक्तावल्याः व्याख्यानावसरे तैः शिवस्य संस्मरणं कृतं। तथा च मंगलश्लोकः चूडामणिकृत विदुः बलैकृत वासुकिः भव भवतु भव्याय लीलातांडव पंडितः। अनेन ज्ञायते अयं खलु विश्वनाथः यथा कृष्णस्य विष्णोः भक्तः तथैव शिवस्यापि भक्तः। अत्र मुक्तावली ग्रन्थस्य निर्माणे यद् बीजं प्रदत्तं तच्च
स्वगिरातै उच्यते निज निर्मित कारिकावली अतिसंक्षिप्त चिरंतनोक्तिभिः विशदीकरवाणी कौतुकान्ननु राजीवदया वसं वदः। नाम राजीव नामक शिष्यस्य न्याय वैशेषिकयोः सम्मतः ये पदार्थाः सन्ति तेषां पदार्थानां सहज रूपेण बोधः स्यात् तदर्थम् इयं मुक्तावली तैः रचिता। तत्र मुक्तावल्यां खण्डचतुष्टयं विद्यते। तत्र प्रथमखण्डः विद्यते प्रत्यक्षखण्डः। प्रत्यक्षखण्डे ये विषयाः सन्ति तेषां विषयाणाम् अत्र यथाकथञ्चित् उपस्थाप्य निर्धारित विषयः प्रत्यक्षपूर्वकम् अनुमानम् इति विषयम् उररीकृत्य अत्र यथामति उपस्थाप्यते। तत्र प्रत्यक्षखण्डे आदौ मंगलस्य सफलत्व साधनानन्तरम् ईश्वरस्य जगत्कारणत्वं तैः साधितं। तदनन्तरं तु वैशेषिकतन्त्रे ये पदार्थाः सन्ति सप्तपदार्थाः द्रव्यादयः तेषां पदार्थानां स्वरूपमपि तैः अत्र उपस्थापितम्। अत्र इदमपि अवधेयम् अयं च मुक्तावली ग्रन्थः न केवलं वैशेषिकपरः न वा न्यायपरः अपितु न्यायवैशेषिकयोः समानतन्त्रत्वात् अयं च ग्रन्थः न्यायवैशेषिकाभिमतः परः। कथम् इति चेत् न्यायशास्त्रे पदार्थतत्त्वज्ञानात् मुक्तिर्भवति इति विचिन्त्य आचार्यैः सूत्रकारैः अख्यपादगौतमैः प्रमाणादि षोडश पदार्थानाम् आदौ उल्लेखः कृतः। तथा च सूत्रम् प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हित्वाभास छलजाति निग्रह स्थानानां तत्वज्ञानान् निःश्रेयसाधिगमः। तादृशीं रीतिं स्वीकृत्य वैशेषिक सूत्रकारैः कणादैः उद्घोषितं धर्म विशेष प्रसूतात् द्रव्य गुण कर्म सामान्य विशेष समवायानां पदार्थानां साधर्म्य वैधर्म्याभ्यां तत्वज्ञानं निःश्रेयस हेतुइति। यद्यपि वैशेषिक सूत्रकारैः अभाव पदार्थस्य उल्लेखः साक्षात् मूलसूत्रे नैव कृतः, तथापि नवमाध्यायस्य प्रथमान्निके अभाव चतुष्टय प्रतिपादनाय चतुर्णां सूत्राणाम् उल्लेखः तैः कृतः। तेषां सूत्राणाम् अभिप्रायं स्वीकृत्य शिवादित्यैः द्रव्यादि भाव पदार्थान् आहत्य च अभाव पदार्थं च अभ्युपगत्य सप्त पदार्थः व्यवस्थापितः। तत्र द्रव्य गुण कर्म सामान्य विशेष समवाय अभावा इति सप्त पदार्थः वैशेषिक तंत्रे प्रसिद्धाः सन्ति। न्यायने ये षोडश पदार्थाः प्रमाणादयः सन्ति तेषां पदार्थानां वैशेषिकाभिमत सप्त पदार्थेषु अंतर्गतत्वात् सप्त पदार्थवादे विरोधं
नैव कुर्वन्ति। अर्थात यदि षोडश पदार्थानां सप्त पदार्थेषु अंतर्भावः संभवति तर्हि सप्त पदार्थवाद एव स्वीकरणीयः, किंतु षोडश पदार्थवादः नैव स्वीकरणीयः इत्यपि तैः न प्रतिपादितः। यतो हि मुक्तावलिकारे उच्यते द्रव्यादय ये सप्त पदार्थाः सन्ति ते वैशेषिकनये प्रसिद्धा नैयायिकानामपि अविरुद्धा। अर्थात षोडश पदार्थवाद स्वीकारे नास्ति काचन विप्रतिपत्ति, तत्र नास्ति काचित् विप्रतिपत्ति। अतएव बहुषु स्थलेषु न्यायाभिमत तत्वानां वैशेषिक अभिमत तत्वानां च साम्यं विद्यते इति कृत्वा न्याय वैशेषिक दर्शनं समानतंत्रम् इति जगति तले प्रसिद्धं विद्यते। तत्र प्रत्यक्षखंडे द्रव्यादि सप्त पदार्थानां स्वरूप निरूपणानन्तरं तेषां पदार्थानां साधर्म्य वैधर्म्यम् एवंच पृथिव्यादि नवद्रव्याणां निरूपणं, तत्रापि विशेषतः चार्वाकादि अभिमता देहात्मवादं निराकृत्य न्यायाभिमतं ज्ञानाधिकरणम् आत्मा इति आत्मवादं मुक्तावलिकारे ही अत्र संस्थापितः। ज्ञानाधिकरण आत्मवादे तयुक्तं शरीरस्य न चैतन्यं मृतेषु व्यभिचारतः तथा त्वं चेदिन्द्रियाणाम् उपघाते कथं स्मृतिः मनोपि न तथा ज्ञानाद्यनध्यक्षं तदा भवेत्। एतेन ज्ञायते शरीरादिकं नैव चैतन्यं, शरीरादिकं परित्यज्य यदि कोऽपि चेतन पदार्थ अस्ति चेत् स एव आत्म पदार्थ एव। तत्र आत्मनि समवाय संबंधेन ज्ञानं तिष्ठति इति ज्ञानाधिकरणम् आत्मा इति नैयायिकानाम् आत्मनः लक्षणम्। तत्र आत्मनि चतुर्दश गुणाः सन्ति। यतो हि चतुर्विंशति इत्याख्येषु गुणेषु चतुर्दश गुणाः आत्मनि तिष्ठन्ति, अन्ये च गुणाः अपि द्रव्ये एव तिष्ठन्ति। अर्थात चतुर्विंशति गुणाः समवाय संबंधेन द्रव्ये एव तिष्ठन्ति। नवद्रव्येषु गुणानां वर्तमानत्वात् गुणाश्रयत्वं द्रव्यत्वमिति द्रव्य सामान्य लक्षणम् आचार्यैः उद्घोषितम्। तर्हि आत्मनि ज्ञानं समवाय संबंधेन तिष्ठति इति ज्ञानम् अपि एकः गुणपदार्थः। तस्य ज्ञानस्य अपरपर्यायः भवति बुद्धि। सा च बुद्धि न्यायवैशेषिकतन्त्रे द्विविधा स्मृति अनुभवभेदात् उक्तं च विश्वनाथेन बुद्धिस्तु द्विविधा मता अनुभूति स्मृतिश्च स्यात् अनुभूतिश्चतुर्विधा प्रत्यक्षमप्यनुमिति तथोपमिति शब्दजे। ज्ञानस्य यद् दैविध्यम् उपपादितं तत्र प्रथमा या स्मृति भवति तस्याः स्मृतेः किं लक्षणम् इति जिज्ञासायां न्यायज्ञैः उच्यते संस्कारमात्रजन्यं ज्ञानं स्मृतिः। अर्थात पूर्वम् अस्माभिः कोऽपि पदार्थः दृष्टः तेन पदार्थदर्शनेन भावनाख्य संस्कारः जातः, स च संस्कार आत्मनि तिष्ठति। पुनः कालांतरे तादृश उद्बोधक संस्कारात् स्मरणं जायते। अतः संस्कार मात्रजन्यं ज्ञानं
स्मृति ही। संस्कार मात्र जन्यम ज्ञानम स्मृति यत् स्मृतेः लक्षणं प्रतिपादितं तत्र ज्ञानपदानुपादाने संस्कारजन्यत्वस्य संस्कारध्वंसे सत्वात् स्मृतिलक्षणस्य तत्र अतिव्याप्ति तदतिव्याप्ते परिहारार्थं ज्ञानपदम् उपात्तम्। संस्कारध्वंसस्य ज्ञानरूपत्वं नास्ति। अर्थात संस्कारमात्रजन्यं यथा स्मृति भवति तथैव संस्कारमात्रजन्यं संस्कारध्वंसोऽपि भवति। कुत इति चेत् स्वध्वंसं प्रति स्वस्यैव कारणत्वम्। अतः स्वकारणेन संस्कारकारणेन संस्कारध्वंसो जन्यते इति कृत्वा संस्कारमात्रजन्यत्वस्य संस्कारध्वंसे सत्वात् तत्र अतिव्याप्ते परिहारार्थं ज्ञानपदम् उपात्तम्। एवञ्च केवलं ज्ञानमिति उच्यते चेत् तर्हि अनुभवादौ अतिव्याप्ति तद्वारणाय संस्कारमात्रजन्यत्वमपि देयम्। अनेन प्रकारेण संस्कारमात्रजन्यत्वे सति ज्ञानत्वं स्मृते लक्षणं फलितं भवति। स्मृतिभिन्नं ज्ञानं च अनुभवः भवति। अर्थात इंद्रिय संस्कार उभयजन्यं ज्ञानम अनुभवः भवति। स च अनुभवः यथार्थ अयथार्थ भेदेन द्विविधः। अयथार्थ अनुभवस्तु अप्रमा शब्देन व्यपदिश्यते। अयथार्थ अनुभवः न्यायशास्त्रे सामान्यतया त्रिविधः संशय विपर्यय तर्क भेदात्। तत्र अनवधारणं ज्ञानं संशयः यथा अयं स्थाणु वा पुरुषो वा। मिथ्याध्यवसायः विपर्ययः यथा सुक्तौ रजतमिति ज्ञानं द्विचन्द्रादि दर्शनम् इत्यादिकं यद् ज्ञानं तद् विपर्यात्मकम्। व्याप्यारोपेण व्यापकारोपः तर्कः। धूमो यदि वह्निव्यभिचारी स्यात् तर्हि वह्निजन्यो न स्यात्। एतादृशं यद् ज्ञानं तदेव तर्कः। यथार्थ ज्ञानं तु प्रमा शब्देन व्यपदिश्यते। यथार्थ अनुभवस्तु न्यायमते चतुर्विधः प्रत्यक्षानुमिति उपमिति शाब्दभेदात्। चतुर्विधानाम् अनुभवानां नाम यथार्थ अनुभवानां साधनमपि चतुर्विधम्। प्रत्यक्षम् अनुमानम् उपमानं शब्दश्च। उक्तं च सूत्रकारेण प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि। तर्हि प्रमापि चतुष्टयं विद्यते प्रमाणमपि चतुष्टयं विद्यते। तत्र प्रत्यक्ष प्रमायः किं लक्षणम् इति जिज्ञासायाम् इंद्रियार्थ सन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यभिचारि व्यवसायात्मकं प्रत्यक्षमिति प्रत्यक्ष लक्षण सूत्रे न्याय सूत्रकारैः उद्घोषितम्। तत्र अव्यपदेश्यम् इति शब्दस्य अर्थः भवति शाब्दभिन्नः। अव्यभिचारि शब्दस्य अर्थः भवति भ्रमभिन्नः। व्यवसायात्मकम् इत्यस्य अभिप्रायो भवति निश्चयात्मकम्। एतेन ज्ञायते शाब्दभिन्नत्वे सति भ्रमभिन्नत्वे सति निश्चयात्मकत्वे सति इंद्रियार्थ सन्निकर्षोत्पन्नं ज्ञानं प्रत्यक्षमिति। शाब्दे अतिव्याप्ति वारणाय अव्यपदेश्य पदम, भ्रमे अतिव्याप्ति वारणाय अव्यभिचारि पदम, संशय अतिव्याप्ति वारणाय व्यवसायात्मकं पदम इति पदत्रयं सूत्रकारैः विशेषण रूपेण उपात्तम्। वस्तुतः लक्षणं तु इंद्रियार्थ सन्निकर्षजन्यं ज्ञानं प्रत्यक्षम्। अर्थात प्रत्यक्ष प्रमां प्रति इंद्रियं करणम् इंद्रियार्थ सन्निकर्ष व्यापारः प्रत्यक्ष प्रमा च फलं भवति। एवञ्च ईश्वर प्रत्यक्षे इंद्रियार्थ सन्निकर्षण्यत्वाभावात्
तत्र अव्याप्ते परिहाराय ज्ञानाकरणकं ज्ञानं प्रत्यक्षमिति मणिकारैः प्रत्यक्ष लक्षणं जन्यानां कृते अजन्यानां कृते च उपात्तम्। एवंच प्रत्यक्ष प्रमां प्रति यद इंद्रियं करणं भवति तानि च इंद्रियाणि षड्विधानि चक्षुरादि भेदेन भवन्ति। इंद्रियार्थ सन्निकर्षस्तु व्यापार भवति, स च सन्निकर्षः न्यायमते द्विविधः लौकिक अलौकिक भेदेन। लौकिक सन्निकर्षः संयोग संयुक्त समवायः, संयुक्त समवेत समवायः, समवायः समवेत समवायः विशेषण विशेष्य भावश्च इति भेदेन लौकिक सन्निकर्षः षड्विधः। तत्र संयोग सन्निकर्षेण द्रव्यादीनां प्रत्यक्षं भवति। द्रव्यगत गुणादि प्रत्यक्षे संयुक्त समवाय सन्निकर्षः, द्रव्यगत गुणगत गुणत्व जाति प्रत्यक्षे संयुक्त समवेत समवाय सन्निकर्षः, शब्द प्रत्यक्षे समवाय सन्निकर्षः, शब्दत्व जाति प्रत्यक्षे समवेत समवाय सन्निकर्षः। एवंच घटाभावद भूतलम इत्यत्र भूतलम विशेष्यम घटाभावश्च विशेषणं भवति। तत्र चक्षुसंयुक्त भूतलं भवति, तत्र चक्षुसंयुक्ते भूतले विशेषणताख्य संबंधेन घटाभावस्य प्रत्यक्षं भवति। एवं भूतले घटाभाव इत्यत्र तु प्रतीतिभेदात् विशेषण विशेष्ययोः वैपरीत्यम् इति न्याय सिद्धांतात् अत्र चक्षुसंयुक्ते भूतले विशेष्यता सन्निकर्षेण घटाभावस्य प्रत्यक्षं भवति इति विशेषण विशेष्य भाव सन्निकर्षेण अभावस्य प्रत्यक्षं भवति इति न्याय सिद्धान्तः। एवंच समवायस्यापि प्रत्यक्षम् अनेन विशेषण विशेष्य भाव सन्निकर्षेण भवति इति नैयायिकानां सिद्धान्तः, परन्तु वैशेषिकानां नये तु समवायः अनुमानगम्यः। समवाय निरूपण प्रसंगे मुक्तावलिकारैः उद्घोषितं द्रव्य गुण कर्म आदि विशिष्ट बुद्धि विशेषण विशेष संबंध विषयः विशिष्ट बुद्धित्वात् दंडी पुरुषवत् इत्यादि अनुमानेन अर्थात गुणवान घटः क्रियावान पुरुषः विशेषण विशेष संबंध विषयः विशिष्ट बुद्धित्वात् इत्यत्र विशिष्ट बुद्धित्व हेतुना विशेषण विशेष संबंध विषयत्वं गुणवान घट इत्याकार का विशिष्ट बुद्ध्यात्मक पक्षे तहि संसाधितम तत्र विशेष्य विशेषणयोः यो हि संबंध स च संबंध समवाय भवति। यतो हि गुणवान घट इत्यत्र गुणास्तु समवाय संबंधेन द्रव्येव तिष्ठन्ति। केन संबंधेन? समवाय संबंधेन इति। अनेन प्रकारेण लौकिक सन्निकर्षाणां प्रतिपादनम् आचार्यैः प्रत्यक्ष खंडे कृतम्। एवंच सामान्य लक्षण ज्ञान लक्षण योगज लक्षण इति अलौकिक सन्निकर्षस्य नाम त्रिविधालौकिक सन्निकर्षस्य विवेचनमपि तैः प्रत्यक्ष खंडे कृतं। परन्तु प्रत्यक्ष निरूपणानन्तरम् अनुमानस्य निरूपणं भवति। किमर्थम् इति जिज्ञासायामुच्यते। आदौ प्रत्यक्षं भवति, यतो हि प्रत्यक्षस्य वरिष्ठत्वात् सर्ववादी सम्मतत्वाच्च सर्वेपि दार्शनिकाः प्रत्यक्ष प्रमाणस्य प्रमाणत्वम् अंगीकुर्वन्ति इत्यतः आदौ प्रत्यक्षस्य स्वरूपं विवेचितं। यथा धूम प्रत्यक्षेन अप्रत्यक्षस्य वह्नेः ज्ञानं भवति,
अतः प्रत्यक्ष निरूपणानन्तरम अनुमानस्य निरूपणम आचार्यैः अत्र उपस्थाप्यते। तथा च उक्तं सूत्रकारेण। अथ तत्पूर्वकम अनुमानम त्रिविधम पूर्ववत् शेषवत् सामान्यतो दृष्टम। तत्पूर्वकम इति कथनेन तत्पदेन तत्र प्रत्यक्षस्य एव ग्रहणं भवति, अर्थात प्रत्यक्ष पूर्वकम एव अनुमानं भवति। प्रत्यक्ष ज्ञानम अंतरा अनुमानस्य कदापि संभवैव नास्ति इति कृत्वा आदौ प्रत्यक्षस्य निरूपणं प्रत्यक्षानन्तरं च अनुमानस्य निरूपणं। तत्र प्रत्यक्ष निरूपणानन्तरम् अनुमान निरूपणेपि कापि संगति विद्यते। सा च संगति अत्र उपजीव्य उपजीवक भाव संगति। उपजीव्यत्वं कारणत्वं, उपजीवकत्वं कार्यत्वं। प्रत्यक्षं तु कारणं भवति, अनुमानं तु कार्यं भवति। अतः प्रत्यक्ष निरूपणानन्तरं कारणस्य निरूपणानन्तरं कार्यस्य अनुमानस्य निरूपणं क्रियते। तत्र या संगति प्रदर्शिता तस्याः संगतेः सामान्य लक्षणं किमिति जिज्ञासायाम् उच्यते। अनन्तराभिधान प्रयोजक जिज्ञासाजनक स्मरणानुकूल संबंधत्वं संगतित्वम्। अर्थात प्रत्यक्षानन्तरं यद् अभिधानं भवति तत् अनुमानाभिधानं भवति। तत्प्रयोजकी जिज्ञासा अनुमानं मे भवतु इत्याकारिका जिज्ञासा। जिज्ञासा तो ज्ञातुम इच्छा जिज्ञासा। इच्छा द्विविधा भवति, फल विषयिनी जिज्ञासा, उपाय विषयिनी जिज्ञासा। फल विषयिनी जिज्ञासां प्रति फलस्यैव कारणत्वम्, उपाय विषयिनी इच्छां प्रति मदिष्ट साधनम ज्ञानम कारणम। अर्थात प्रयोजकी या जिज्ञासा अनुमानं में भवतु इत्याकारिका या जिज्ञासा, तस्याः जिज्ञासायाः जनिका भवति अनुमानं मदिष्ट साधनम। अर्थात अनंतराभिधान प्रयोजक जिज्ञासा जनक यद ज्ञानम अनुमानं मदिष्ट साधनम इत्याकारकम ज्ञानम तत्स्मरणानुकूल संबंधत्वं नाम अनुमाने प्रत्यक्ष उपजीवकत्वं विद्यते इत्याकारकः संबंध तत्र गृह्यते। अतः प्रत्यक्ष निरूपणानन्तरं कार्यकारणभाव संगत्या अनुमानस्य निरूपणं क्रियते। तच्च अनुमानं त्रिविधं पूर्ववत् शेषवत् सामान्यतो दृष्टम् इति अनुमानस्य त्रैविध्यं सूत्रकारे उद्घोषितम्। पूर्ववत् अनुमानं तावत् यत्र कारणेन कार्यस्य अनुमानं भवति तत्र इदमपि अवधातव्यम्। अनुमीयते अनेन इति यदि करणल्यूटा क्रियते तर्हि अनुमान शब्दस्य अर्थः भवति अनुमिति साधनम्। अनुमीयते इति भावल्यूटा यदि स्वीक्रियते तर्हि अनुमानम् अनुमितिरेव। अत्रापि यत्र कारणेन कार्यस्य अनुमितिर्भवति अत्र तु अनुमित्यर्थे एव अनुमान शब्दस्य प्रयोगः। यथा आकाशादौ मेघोन्नतिं दृष्ट्वा वृष्टि भविष्यति इत्याकारकं यद् अनुमानं क्रियते तत् पूर्ववत् अनुमानम्। अथवा घनगर्जन श्रवणेन अस्माभिः आकाशादौ मेघोन्नति अस्ति इति यद् ज्ञानं क्रियते तदपि पूर्ववत् अनुमानम् एव। भाष्यकारैः एतादृशम् उदाहरणमेव तत्र प्रतिपादितं यथा मेघोन्नत्या वृष्टि भविष्यति इति। अर्थात कारणेन कार्यस्य अनुमानं, कपालेन घटस्य अनुमानम् इत्यादिकम् अनुमानं तु पूर्ववद् अनुमानम्। यत्र तु कार्यं दृष्ट्वा कारणस्य अनुमितिः क्रियते तादृशानुमानं तु शेषवद् अनुमानम्। तथा हि नद्यां जलस्य पूर्णत्वं दृष्ट्वा
भूतावृष्टि इति या अनुमिति क्रियते तादृशानुमानं तु अत्र शेषवत् अनुमानम्। यतो हि मेघं विना नद्या पूर्णत्वं नैव संभवति, अतएव नद्याः पूर्णत्वं दृष्ट्वा भूतावृष्टे यद् अनुमानं भवति तादृशानुमानं तु शेषवदनुमानं। प्रकृतेऽपि वह्निजन्यो धूमो भवति, धूमं दृष्ट्वा पर्वतादौ वह्नेः अनुमितिः क्रियते, एतादृशं यद् अनुमानं तत् कारणेन कार्यस्य अनुमानं भवति इति कृत्वा, अर्थात् कार्यं दृष्ट्वा कारणस्य अनुमानं भवति। यतो हि धूमस्य कारणं तु वह्निः भवति, परन्तु कार्यं भवति धूमः। कार्यं धूमं दृष्ट्वा कारणस्य वह्नेः अनुमितिः पर्वतादौ क्रियते, एतादृशी अनुमितिस्तु शेषवत् अनुमानपरकम्। एवञ्च सामान्यतो दृष्टं च यथा उदयाचले सूर्यस्य उदयः भवति, अस्ताचले पश्चिमायां दिशि तु अस्तः भवति, तत्र सूर्यस्य या गति भवति सा गति प्रत्यक्ष प्रमाणेन अस्माभिः ज्ञातुं नैव शक्यते इति कृत्वा सूर्यस्य गतिमत्वं विद्यते। तस्य गतिमत्वस्य ज्ञानं तु येन अनुमानेन भवितुम् अर्हति तादृशम् अनुमानं सामान्यतो दृष्टानुमानम्। मन्ये सूत्रकारैः एतादृशं यत् त्रैविध्यम् अनुमानम् उपपादितं तत् स्वार्थानुमानम् एव। कुत इति चेत् अग्रे गत्वा अवयवपदार्थस्य उल्लेखः सूत्रकारैः कृतः। अवयवनिरूपणावसरे तैः सूत्रकारैः प्रतिज्ञातं प्रतिज्ञाहेतु उदाहरण उपनय निगमनानि पंचावयवाः। अर्थात प्रतिज्ञाहेतु उदाहरण उपनय निगमनानि इति जे पंचावयवाः सन्ति तेषां पंचावयवानां सहकारेण एव परस्य अनुमितिर्भवति इति कृत्वा तादृश यत् साधनं पंचावयवं वाक्यं तदेव परार्थानुमानम्। अतः अग्रे नव्यनैयायिकैः अनुमानं द्विविधमिति प्रतिपादितं स्वार्थं परार्थं च। स्वप्रतिपत्ति हेतुः स्वार्थानुमानं, परप्रतिपत्ति हेतुश्च परार्थानुमानं। न्याय अप्रयोज्यं यदनुमानं भवति तत् स्वार्थानुमानं, न्याय प्रयोज्यं यदनुमानं भवति तत् परार्थानुमानं। जेन पुरुषेण महानसादौ धूमे वह्निव्याप्ति गृहीता तेनैव पुरुषेण कश्चित् पर्वतादौ अविच्छिन्नं धूमरेखां यदि स एव पुरुषः पश्यति तदनन्तरं धूमो वह्निव्याप्य इत्येवं व्याप्तिस्मरणं तस्य पुरुषस्य भवति। तदनन्तरं च वह्निव्याप्य धूमवान् अयं पर्वत इत्याकार का परामर्श तस्य पुरुषस्य जायते। तदनन्तरं च पर्वतो वह्निमान् इति या अनुमिति तस्य पुरुषस्य भवति, सा च अनुमिति स्वार्थानुमिति। परन्तु परप्रतिबोधनाय पंचावयवानां वाक्यानां साहाय्यम् अस्माभिः गृह्यते। प्रतिज्ञा हेतु उदाहरण उपनय निगमनानि इति पंचवाक्यानां समुदाय एव न्याय भवति। न्यायवाक्येनैव परस्य अनुमितिर्भवति इति कृत्वा पंचावयवानां वाक्यानां परार्थानुमिति हेतुत्वं संगच्छते। एवञ्च न्यायशास्त्रे अनुमानस्य भित्तिः भवति हेतुः, तत्रैव अनुमितिर्भवति यत्र हेतुः अस्ति। हेतोः प्रत्यक्षे सति अप्रत्यक्षस्य साध्यस्य अनुमितिर्भवति। तर्हि स्थलस्यापि अपेक्षा विद्यते, स्थलेपि चतुष्टयस्य पदार्थस्य अपेक्षा विद्यते। पक्ष साध्यं हेतुः दृष्टान्तश्च। येन साधनेन यस्य यत्र साध्यते तदेव साध्यं
जेन साधनेन साध्यते तादृशं साधनं हेतुः यत्र साध्यते स च पक्षः यं च दृष्टान्त रूपेण संगृह्य साध्यस्य सिद्धि क्रियते यत्र च लौकिक परीक्षकाणां बुद्धिसाम्यं भवति तादृश एव पदार्थ दृष्टान्त पदवाच्य भवति। यथा पर्वतो वन्यमान् धूमात् महानसवत् अत्र पर्वतः पक्षः वन्ये साध्यः धूम हेतुः मानसं च दृष्टान्तः। यथा यत्र यत्र धूमो अस्ति तत्र तत्र वह्निरपि अस्ति यथा महानसे प्रतीयते तथैव पर्वतादौ धूमं दृष्ट्वा वह्नेरपि अनुमिति क्रियते अतः अत्र वह्ने साध्यं भवति पर्वतादौ वह्ने सिद्धि क्रियते अतः पर्वतः पक्ष भवति धूम साधनेन क्रियते इति धूमः हेतु भवति। स च हेतुः न्यायमते त्रिविधः केवलान्वयी अन्वय व्यतिरेकी केवल व्यतिरेकी भेदात्। यत्र विपक्ष नास्ति अर्थात तत्र पंचरूपस्यापि उल्लेखः क्रियते पक्षसत्वं सपक्षसत्वं विपक्षासत्वं अबाधितत्वं असत्प्रतिपक्षितत्वं इति पंचरूपाणि भवन्ति। तत्र केवलान्वयी हेतौ विपक्षासत्वस्य विद्यमानता एव नास्ति एवंच यत्र सपक्षेव नास्ति तादृश हेतुः केवल व्यतिरेकी। यत्र तु एतानि पंचरूपाणि नाम पक्षसत्वं सपक्षसत्वं विपक्षासत्वं अबाधितत्वं असत्प्रतिपक्षत्वम् इति पंचरूपाणि भवन्ति तादृश हेतुः अन्वय व्यतिरेकी। अनेन प्रकारेण न्यायज्ञैः अनुमान खंडस्य अध्ययनात् प्राक् अनुमाने जे पदार्थाः सन्ति अर्थात अनुमान संदर्भिता जे पदार्थाः सन्ति तेषां पदार्थानाम् अत्र प्रकरणे अस्मिन् पाठ्यक्रमे अस्माभिः यथामति अत्र विचारः कृतः एवंच अनुमानं प्रत्यक्षपूर्वकमेव भवति प्रत्यक्षम् अंतरा अनुमानस्य गतिरेव नास्ति यतो हि लिंगदर्शनम् अंतरा लिंगिनः ज्ञानं कदापि भवितुं नार्हति इति धिया प्रत्यक्षपूर्वकम् एव अनुमानं भवति। उक्तं च यथा सूत्रकारेण तत्पूर्वकं न प्रत्यक्षपूर्वकम् अनुमानं त्रिविधं पूर्ववत् शेषवत् सामान्यतो दृष्टभेदेन एतेन ज्ञायते प्रत्यक्षपूर्वकमेव अनुमानं भवति। यद्यपि न्यायशास्त्रे प्रत्यक्षस्य प्राधान्यं तथापि अनुमानस्यापि प्राधान्यं कुत इति चेत् प्रत्यक्ष परिकल्पितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिका इति वाचस्पति मिश्र वचनानुरोधेन अस्माभिः निश्चप्रचं वक्तुं शक्यते। यथा प्रत्यक्षस्य महत्त्वं विद्यते न्यायशास्त्रे तथैव अनुमानस्यापि प्राधान्यं विद्यतेव। यथा गुरुवर्यैः कुत्रचित् स्थले उद्घोषितं रामायणे यथा हनुमतः प्राधान्यं तथैव न्यायशास्त्रे अनुमानस्य प्राधान्यम् अतएव न्यायशास्त्रे अनुमानस्य प्राधान्यं परिलक्ष्य कौटिल्यैरपि उक्तं प्रदीपः सर्वविद्यानाम् उपाय सर्वकर्मणाम् आश्रय सर्वधर्माणां शाश्वत आन्वीक्षिकी मता अर्थात 14 विद्यास्थानेषु न्यायशास्त्रस्य एव प्राधान्यं विद्यते। धन्यवादः।